तलोहिताम् येषां पुरुषाणमेषाम् पशूनामभेर्माराम् येषां किञ्चमहामथाम् या ते रुद्र शिवा तनो शिवा विश्वः वेशजम् शिवरुद्रस्य वेशजम् अयानो मृडसेवस्य इमाहं रुद्राय तौभश अपार्थिना क्षेत्राय प्रपरामहे मतिम् यदा न समसाध्यपदः चतुष्पदः विश्वां पुष्टां ग्रामे अस्मिन् हाद्राम् मृढानो रुद्रतनामय स्पृधां क्षेत्राय नमस विधामधाम् यच्छञ्च यच्छा मुनराय जापेधाम् तदश्याम तव रुद्रप्रणिधौ भानः महन्तमुदभानाम् अर्भगम्भानाम् मुक्षन्तमुदभानाम् मुक्षम्भानाम् हरिभीतराम् गोतामातरप्रियमानस्तनवरुद्रवीरिषः मानस्तोके कलयमानम् आयुष्मानो घोषमानस्तेषुरीरिषः वीरन्माना रुद्रभाविता वधिरस्वन्तु नमस विरेमते अराच गोक्षवता पुरुषाग्ने क्षेत्राय सुमनमस्मेत हस्ते ಗಡಿ